वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। यस्तावत् तिस्रः ऋचः अस्माभिः अधिगताः इयं चतुर्थी ऋक् इदानीम् अर्थचिन्तनार्थं परिगृह्यते। याम् इषुं गिरिशन्त हस्ते बिभर्ष्य अस्तवे शिवां गिरित्र तां कुरु मा हिंसीः पुरुषं जगत्। मा हिंसीः पुरुषं मा हिंसीः पुरुषं जगत्। अत्र याम् इषुं गिरिशन्त हस्ते बिभर्षि अस्तवे। हस्ते बिभर्षि अस्तवे इत्यत्र विश्लेषेण बिभर्ष्यस्तवे इति क्षैप्राक्षरयोः क्षैप्राक्षरस्य विश्लेषेण अष्टाक्षरत्वं भवति। शिवां गिरित्रतां कुरु इति अष्टौ अक्षराणि। मा हिंसीः पुरुषं जगत् इत्यपि अष्टौ अक्षराणि। मा हिंसीः चेत् नवाक्षराणि भवन्ति। मा हिंसीः पुरुषं जगत्। परन्तु अत्र एकाक्षरं न्यूनता भाति। यामिषुं गिरिशन्त तस्मात् एकाक्षरं न्यूना निचित् अनुष्टुप्यं भवति। याम् इषुं गिरिशन्त गिरिशन्त इति सम्बोधनस्य बहवः अर्थविशेषाः पूर्वस्मिन्नेव श्लोके मन्त्रे प्रस्तुताः मया विवृताः। त एव अर्थाः अत्रापि गृह्यन्ते। शिवपरतया वा प्राणपरतया वा विष्णुपरतया वा। मन्त्रे तावत् अर्थान्तरकरणं नातीव अपेक्षितं, परन्तु नाम्नः अर्थान्तरकरणे विष्णुपरतः वा स्यात् प्राणपरतः वा स्यात् शिवपरतः वा स्यात्। अत्र हे गिरिशन्त इति सम्बोधनमात्रं। गिरिशं तनोति गिरिशस्य अन्तः यस्मात् गिरिशस्यापि अन्तः अन्तकः इति नारायणोऽपि भवति प्राणोऽपि भवति। गिरेः शं तनोति गिरिस्थित्वा शं तनोति गिरौ इति बहवो अर्थाः। तादृशः गिरिशन्तः शिवः नारायणः प्राणो वा तं सम्बोध्य भक्तः वदति हे गिरिशन्त याम् इषुं हस्ते बिभर्षि। इदानीं प्रयोगार्थम् इषुः हस्ते गृहीता वर्तते, ज्यायां निहिता वर्तते। यदा हस्तः मुच्यते तदानीम् इषुर्धावति। तस्मात् इदानीं तव हस्ते विषुर्वर्तते। किमर्थम्? अस्तवे अस्तवे तवै हन्तवावो हन्तवै इति वर्तते। हन्तुम् इति वक्तव्ये हन्तवै इति उच्यते। आहो हन्तवे तवै तवेन् इति प्रत्ययद्वयं वेदेषु पठ्यते। हन्तुम् इति वक्तव्ये हन्तवे इति हन्तवै इति। एवम् अस्तुम् असितुं निरसितुम् इति वक्तव्ये अस्तवे अस्तवै इति रूपं भवति। अस्तोः अस्तवे चरितोः चरितुम् इति वक्तव्ये चरितोः। हन्तुम् इति वक्तव्ये हन्तोः इत्यादि रूपाणि भवन्ति। अत्र अस्तवे इति उच्यते। अस्ते अस्तवे इति निरसितुम् इत्यर्थः। शत्रुन् निरसितुं पापिनम् असुरं निरसितुं याम् इषुं हस्ते बिभर्षि। तत्र अयं प्रार्थयते तव अस्त्रस्य विषयः अहं मा भूवमि। अहं तव अस्त्रस्य विषयः मा भूवम्। शिवां गिरित्र तां कुरु। ताम् इषुं मद्विषये शिवां कुरु। अहिंसकां हिंसां शत्रुषु विषये ता अशिवा भवतु, शत्रून् सा नाशयतु, परन्तु मद्विषये अनाशिनी भवतु। शिवां गिरित्र तां कुरु मा हिंसीः पुरुषं जगत्। केवलं न मद्विषये किन्तु पुरुषं जगत् मा हिंसीः। हिंसार्थम् इषुः प्रयुज्यते, परन्तु कान् हिंसितुं? पुरुषं जगत् मा हिंसीः। ये पुरुब्रह्मगुणाधिक्यात् तज्ज्ञानात् पुरुषः स्मृतः इति। पुरुषः इत्युक्ते पुरु सर्वोत्कृष्टं परं ब्रह्म सरति जानाति इति पुरुषः ब्रह्मज्ञानी इत्यर्थः। पुरुषं जगत् ज्ञानिवर्गं मा हिंसीः। अज्ञानिनः ये तामसाः वर्तन्ते तान् यथेच्छं ते हिंस्यन्ताम्। अत्र एकं विशेषणं पूर्वत्र अप्रस्तुतम् अनुक्तं गिरित्रा इति।
पुरुषं जगदित्यत्र अन्ये सर्वेपि एतावत्पर्यन्तं ये व्याख्यातारः ते भणन्ति पुरुषं परिवारजनं जगदिति पश्वादिकमिति। अस्माकं गृहे पुरुषाः परिवारतया वर्तन्ते, सेवकगणाः, तानपि मा हिंसीः, जगदिति तदतिरिक्तं पश्वादिकम् इति भणन्ति। तथा व्याख्याने औचित्यम् अर्थविशेषलाभः नास्ति, किमपि औचित्यमपि किमपि नास्ति। तस्मात् निष्कृष्टतया यथा हिंसा, केषु हिंसा न कर्तव्या, ये भगवद्भक्ताः ये भगवज्ञानिनः तेषां हिंसा न कर्तव्या, ये तद्विरोचिनः भगवद्वेषिणः तेषां कृते तावत् अस्त्रम् उपयुज्यताम्। तस्मात् पुरुषं जगदित्यस्य ज्ञानिलोकः इत्यर्थः वेदे विशिष्य उपयुज्यते, तस्मात् तथा अर्थः मया निरूपितः। गिरिशन्तः अत्र गिरित्र इति विशेष्य सम्बोध्यते। गिरित्र इति शिवस्य कैलासे तिष्ठन् गिरिं कैलासपर्वतं त्रायते इति गिरित्रः इति शिवस्य प्रसिद्धं नाम। प्राणश्चेत् गिरि, गी शब्दस्य सप्तमी, गिरि वाग्देव्यां भारत्यां स्थितः सन् अस्मान् अध्येतॄन् त्रायते, भारतीं च त्रायते। गिरि स्थितः सन् भारतीं त्रायते, गिरि वाग्देव्यां स्थितः वाग्द्वारा शास्त्राध्ययने प्रवृत्तान् अस्मान् त्रायते इति गिरित्रः। एवं गिरिः इत्यस्य शिव इत्यर्थः पुरस्तात् मया उक्तः। गिरति, जगद्गिरति इति गिरिशिवः, तमपि त्रायते इति गिरित्रः। एवं गिरिः इत्यस्य निघण्टौ यास्कप्रभृतिभिः जलं गिरति इति गिरिः इति मेघः इत्यर्थः उक्तः। तस्मात् निघण्टु प्रसिद्धो अर्थः मेघ इति। तस्मात् गिरिं मेघे स्थित्वा वर्षणेन गिरौ स्थित्वा मेघे स्थित्वा जलस्य वृष्टिदानेन लोकान् त्रायते इति गिरित्रः। जगत् त्रायते। एवम् अपरः विशिष्टो अर्थः गिरिपक्षविनाशकाले वायुः मैनाकं ररक्ष सः सपक्षः समुद्रे न्यवसदिति कथा महाभारततात्पर्ये अपि आचार्यैः उक्ताः। शालो हरस्य गिरिपक्षविनाशकाले। तस्मात् हरश्यालस्य हरश्यालः यो गिरिः मैनाकः तं पक्षरक्षणेन त्रायते इति गिरित्र इति विशिष्य वायोः नाम भवति गिरित्र इति। गिरिं पर्वतं मैनाकं पक्षच्छेद भयात् त्रायते इति गिरित्रः। विष्णुपरतयापि एते अर्थाः सम्भवन्ति। गिरिं पर्वतं त्रायते, गिरिं गिरिशं त्रायते, गिरिं जगद्गिरणाद् वायुं त्रायते, गिरिं मेघं च त्रायते। सर्वेऽर्थाः गिरिं सर्वेषामपि त्राणं विष्णुरेव किल। तस्मात् गिरिं पर्वतं गिरीन् पर्वतान् त्रायते, गिरिं गिरीशं त्रायते, गिरिं प्राणं त्रायते, गिरिं मेघं च त्रायते। एवं गिरि इत्यस्य वाग्देवतायां न केवलं भारत्यां मुख्या वाग्देवता रमा, तस्मात् लक्ष्मीः गिरि इत्युच्यते। गिरि इति लक्ष्म्याम् इत्यर्थः। वाग्देवतायां लक्ष्म्यां स्थितः जगत् त्रायते तद्वारा। एवं गिरिवाची वेदवाची वाच्यत्वेन स्थितः त्रायते, तस्मात् गिरित्रः। वेदवाची वाच्यत्वेन स्थितः ज्ञानिनस्त्रायते, तद्विदः वेदविदः ये तान् त्रायते। एवं गिरिशब्दस्य अक्षरव्यत्यासेन गुरुरित्यर्थः अपि पूर्वमुक्तः। तस्मात् गिरीन् गुरून् त्रायते, गुरुषु सन्निधाय गुरून् शिष्यांश्च त्रायते इति गिरित्रः। यथा सहनावतु इति स्फुटं प्रतीयमानत्वात्। एवं गिरित्र इति सम्बोधनं विष्णुपरतया योजनीयम्। एतावदेव। अन्ये अर्थाः यामिषुं गिरिशन्तः अस्ति बिभर्षि, हस्ते बाणं बिभर्षि, हस्ते धनुः बिभर्षि, हस्ताभ्यां दानं प्रयुङ्क्षे इत्यादयः प्रयोगाः केवलं धनुर्विषयः बाणविषयः। शत्रुसंहारसाधनं सर्वमपि धनुशब्देन उच्यते। सर्वप्रहरणायुधः किल सः प्रहरणानीति। विशिष्य धनुः यस्मात् भगवतः संहारोपयुक्तं शार्ङ्गं धनुः इति शास्त्रेषु पठ्यते। यच्च शार्ङ्गं धनुः अंशतः ब्रह्मणे ददौ, अंशतः शिवाय ददौ, अंशतः इन्द्राय च ददामि इति शास्त्रेषु पठ्यते। तस्मात् धनुषः प्राधान्यं। तदानीं
वेदकाले क्षत्रियाणां शत्रुनिग्रहाय प्रधानम् आयुधं धनुरेव आसीत्। ततश्च धनुः इत्युच्यते। धनुःशब्देन न केवलं धनुः गृह्यते, शत्रुनिवारणसाधनं सर्वमपि धनुःशब्देन उच्यते। शत्रुसंहारसाधनत्वं ग्राह्यतावच्छेदकं यद्यत् संहारसाधनं तत्सर्वमपि धनुःशब्देन उच्यते। सिंहग्राहिकया धनुरित्युच्यते, इषुः इत्युच्यते। शिवेन पंचमो मंत्रः। शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगत् अयक्ष्मं सुमना असत् इति। अत्र शिवेन वचसा त्वा इति प्रथमपादे सप्ताक्षराणि दृश्यन्ते। यथा अष्टाक्षराणि स्युः तथा उच्चारणीयं। तथा शिवेन वचसा तु वा अष्टाक्षराणि। शिवेन वचसा तु वा गिरिशाच्छा वदामसि। अत्र पक्षद्वयं वर्तते। केचन विद्वांसः तथा उच्चारं नानुमन्यन्ते। शिवेन वचसा त्वा इत्येव उच्चारणीयम् इति। तर्हि अष्टाक्षरत्वं कथं? ते निचिरत्वमेव वदन्ति। दयानन्दसरस्वती प्रभृतयः अस्याम् अनुष्टुप्तं नानुमन्यन्ते, निचिदनुष्टुप् इति वदन्ति। शिवेन वचसा त्वा इति न वक्तव्यं, शिवेन वचसा त्वा इत्येव वक्तव्यमिति तेषाम् आशयः। परन्तु प्राचीनाः अनुक्रमणिकाकाराः प्राचीनाः सर्वेपि अस्य अनुष्टुप्तं मन्यन्ते विश्लेषेण। पिङ्गलनागोप्याः क्षैप्रसंयोगान् व्यूहयत इति। क्षैप्राक्षराणि व्यूह्यैव अक्षरगणना कर्तव्या इति प्राचीनानां सम्प्रदायः। तस्मात् शिवेन वचसा त्वा न तु स्फुटं त्वा इति, नापि स्फुटं त्वा इति, तन्मध्ये शिवेन वचसा त्वा तत्सवितुर्वरेण्यं, वरेण्यम् इति न, वरेण्यम् एवम् उच्चारणीयं। तस्मात् अष्टाक्षरत्वं सेष्यति केवलानुष्टुप्यं। शिवेन वचसा त्वा गिरिशाच्छा वदामसि। अत्र अच्छ इति पदं संहितायाम् अच्छा इति दैर्घ्यं भवति। अच्छ वदामसि इति। अच्छ इति पदम्। अच्छ इत्यस्य कोऽर्थः इत्यत्र प्राचीनानां महान् विवादः श्रूयते। केचित् प्राचीनाः ऋषयः अच्छ इत्यस्य कथमिति न ज्ञायते, अच्छ इत्यस्य प्राप्तुम् इत्यर्थः इति वदन्ति। अच्छ वदामसि इत्यस्य प्राप्तुं वदामः इत्यर्थः। परन्तु यत् हिन्दीभाषायां प्रयुज्यते अच्छ इति, स एव अर्थः वेदेपि समीचीनः। अच्छ इति सम्यक् इत्यर्थः। स च अत्र सङ्गच्छते। श्रूयतां, शिवेन वचसा त्वा गिरिश अच्छा वदामसि। अच्छा वदामः, सम्यक् स्तुमः इत्यर्थः। त्वां सम्यक् स्तुमः केन? शिवेन वचसा। शिवेन माङ्गलिकेन वेदवचसा त्वां सम्यक् स्तुमः इत्यर्थः। त्वां प्राप्तुं स्तुमः इत्यर्थः इति प्राचीनः। अच्छा वदामसि इत्यस्य। शिवेन वचसा त्वा गिरिशाच्छा वदामसि। त्वामच्छ, त्वां प्राप्तुं शिवेन वचसा वदामः इति प्राचीनानां व्याख्यानं। सायणः तथा व्याचख्यौ। तस्य मूलं तु शाकपूर्णिवचनं। शाकपूर्णिः अच्छा प्राप्तुम् इति वर्तते। शिवेन वचसा त्वा गिरिश अच्छा वदामसि। शिवेन माङ्गलिकेन वेदवचसा गुणप्रतिपादकेन केनापि वचसा, न केवलं वेदवचसा, भगवद्गुणप्रतिपादकेन भगवन्महिमप्रतिपादकेन केनापि वचसा, स्वकृतेन वा स्यात्, प्रकृतेन वा स्यात्, पौरुषेण वा स्यात्, अपौरुषेण वा स्यात् वचसा। हे गिरिश, पूर्वं गिरिशन्तः आगतः, तत्परं गिरित्रः आगतः, इदानीं गिरिशः श्रूयते। तदर्थं पश्चात् शिवेन वचसा त्वां वदामः। कथं? यथा न सर्वमिज्जगत् अयक्ष्मं सुमना असत्। यथा येन प्रकारेण नः इदं सर्वं जगत्, ज्ञानसमुदाये इत्यर्थः। जगदिति गच्छति भगवन्तं प्रति इति जगति ज्ञानसमुदाये एव जगच्छब्देन उच्यते। न तु यत्किञ्चित् जगत् जडं वा चेतनजातं वा। सर्वम् इत्, सर्वमेव जगत् इति एव अर्थे। इत् ईम् इति एतद्वयं एवार्थे वेदेषु पठ्यते। यथा सर्वमेव इदं जगत् सुमनाः असत्। सुमनाः इति पुल्लिङ्गतया प्रयुज्यते।
सुमनाः इत्यस्य सुमनः इत्यर्थः नपुंसकलिङ्गतया तत् परिवर्तनीयं यतः जगच्छब्दः विशिष्य साधकान् पुरुषान् वक्ति अतः पुल्लिङ्गः प्रयुज्यते शब्दोऽपि पुल्लिङ्गः तत्र प्रयुक्तः सुमनाः शोभनमनाः असत् स्यात् इत्यर्थः असत् भवतु अस्तु अस्तु भवतु इत्यर्थे असत् इति प्रयुज्यते सुमनाः असत् शोभनमनाः भगवद्विषयक मनः सुमनः इत्युच्यते सु इति यः गुणपूर्णः यः सुखरूपः स्वित्यानन्दसमुद्दिष्टः यः सुखरूपः यः शुभगुणसम्पन्नः स एव सु इत्युच्यते तस्मात् सु इत्यस्यैव भगवान् इत्यर्थः सकारः अकयप्रविसम्भूमसखः समिति सु इति सम् इति स इति च भगवद्वचनान्येतानि अक्षराणि भवन्ति तस्मात् सु सुखरूपे भगवति मनः यस्य सः सुमनः निरन्तरं तथा सौमनस्यमपि सुमनशब्दार्थः सौमनस्यं प्रसन्नचेतस्त्वं सदापि न क्वापि द्वेषः न क्वापि असहनः न क्वापि असूया सर्वत्र सर्वेष्वपि प्रसन्नं शान्तं शुभचिन्तकञ्च मनः यस्य सः सुमनः भवति अयक्ष्मं तथा अयक्ष्मं सुमनः इत्युच्यते यक्ष्मेति वस्तुतः यक्ष्मम् इति यक्ष्मा इति क्षयरोगस्य विशेषनाम परन्तु शास्त्रेषु विशिष्य वेदे यक्ष्मशब्दः रोगवाचकः सामान्यतः रोगवचनो भवति न तु क्षयरोगः सामान्यतः रोगः गदः गदः यक्ष्मशब्देन उच्यते अयक्ष्मम् अगदम् इत्यर्थः किमित्थं भवति अयक्ष्मम् अगदञ्च यथा स्यात् सर्वं ज्ञानिवृन्दम् अयक्ष्मम् अगदञ्च यथा स्यात् अयक्ष्मम् इत्यनेन देहदार्ढ्यम् उच्यते सुमनाः इत्यनेन मनोदार्ढ्यम् आधिव्याधिराहित्यम् उभाभ्यां पदाभ्याम् उच्यते अयक्ष्मं रोगरहितं निरुजं शरीरं यथा स्यात् एवं सुमनः शुद्धं मनः रोगरहितं मनः रोगरहितो देहः उभयमपि यथा रोगरहितं स्यात् तथा असत् यथा स्यात् तथा कुरु तदर्थं शिवेन वचसा त्वां स्तुमः अत्र अर्थव्यत्यासः न केवलं सम्बोधनं पदं तत्रैव निर्वचनेन सर्वमपि सेत्स्यति गिरिशा इति सम्बोधनं भवति गिरिशेति गिरौ शेते इति गिरिशः इति शिवस्य गिरौ कैलासे शेते इति गिरिशः शिवः प्राणः गिरौ मेघे गिरौ शिवे गिरिवाग्देव्यां शेते इति गिरिशः प्राणः भगवती च यथा पूर्वं शिवे गिरौ प्राणे गिरौ मेघे गिरिवाग्देव्यां रमायां शेते तिष्ठति इति नारायणः न केवलं तावत् गिरिषु शेते रामावतारे वनवास अरण्येषु चित्रकूटादिषु गिरिषु शेते इति गिरिशः उच्यते न केवलं तावत् व्यासः नरनारायणौ च हिमगिरौ शेरते इदानीमपि पुरापि अशेरत इदानीमपि शेरते नरनारायणात्मना व्यासात्मना च हिमगिरौ शेते इति गिरिशः न केवलं तथा गिरिः अस्मिन् शेते कूर्मावतारे गिरिः अस्मिन् शेते इति च गिरिशः एवं गिरिः इति ब्रह्मगिरिः मूर्धा उच्यते इत्युक्तं तस्मात् गिरौ शिरसि पंचेन्द्रियप्रेरकतया चक्षुश्रोत्रमनोवाक्प्राणः इति पञ्चानाम् इन्द्रियाणां प्रेरणार्थं गिरौ ब्रह्मगिरौ मूर्धनि शेते इति च गिरिशः इति गिरिशशब्दः विशेषतः विष्णुवाचकः अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहिंश्च अहिगुश्च इति वक्तव्यं वा अहिंश्च सर्वान् जम्भयन् सर्वाश्च यातु धानियः अत्र अध्यवोचदधिवक्ता अष्टवक्षराणि वर्तन्ते प्रथमो दैव्योऽभिषक् सप्ताक्षराणि वर्तन्ते प्रथमो दैवीयोऽभिषक् इत्यष्टाक्षराणि भवन्ति अहिंश्च सर्वान् जम्भयन् अत्र अष्टवक्षराणि वर्तन्ते तुरीये पादे प्रथमपादे द्वितीये चरणे
दैव्यः इति त्र्यक्षरत्वसम्पादनेन अष्टाक्षरत्वं, तुरीये पादे सर्वाश्च यातु धान्यः इति वर्तते। सर्वाश्च यातु धान्यः इत्यत्र सर्वाश्च यातु धान्यः इति विश्लेषेण अष्टाक्षरत्वम्, अन्यथा अक्षरद्वय ह्रासः भवति। द्वितीयतुरीयोः क्षैप्राक्षरविश्लेषेण अत्र यातु धान्यः इति यकारः क्षैप्रमक्षरं, पूर्वं दैव्यः इत्यत्रापि यकारः क्षैप्रमक्षरं, यकारस्य क्षैप्राक्षरस्य विश्लेषेण अनुष्टुप्तं स्यस्यति। अत्र अहिंश्च सर्वान् जम्भयन् सर्वांश्च यातु धान्यो अथराचीः परासु वा इति पदद्वयं वाजस्नेयसंहितायाम् अधिकं पठ्यते। अध्यवोचत् इति स्तौति भगवन्तं, भगवान् अध्यवोचत्। भगवान् इति शिवोऽपि स्यात्, प्राणोऽपि स्यात्, नारायणोऽपि स्यात्। भगवान् अध्यवोचत्, शिवः प्राणो नारायणो वा अध्यवोचत्। अध्यवोचत् इत्यस्य न तु भूतार्थता, अधिवक्तु इत्यर्थः। अधिकं प्रमेयम् अस्मान् प्रति उपदिशतु। अध्यवोचत् यतः स एव अधिवक्ता, अधिकं वक्तुं स एव प्रभवति, तस्मात् यतः स एव अधिवक्ता, सर्वाधिकः वक्ता, सर्वाधिकं वक्तुं शक्तः स, तस्मात् सर्वाधिकं प्रमेयं वक्तुं प्रभवन् सर्वाधिकः वक्ता स एव, तस्मात् अस्मान् प्रति अधिकं प्रमेयजातम् उपदिशतु। अध्यवोचत्। सायणस्य एवं वक्ति अस्मान् अध्यवोचत्, वयमेव अधिकाः इति अस्माकम् अधिकत्वं घोषयति भगवान् इति। अध्यवोचत् अस्माकम् अधिकत्वं वदतु इति तथा व्याख्याति। वस्तुतस्तु अधिकत्वम् अवोचत् इति नार्थः, अधिकम् अवोचत् इत्येव सरलतः अर्थः। अध्यवोचत् अस्मान् अधिकम् अस्माकम् अधिकं श्रेष्ठं प्रमेयम् अवोचत् वदतु, वक्तु इत्यर्थः। उपदिशतु इति यावत्। यतः स एव अधिवक्ता, वक्तृषु अधिकः, अधिकस्य वक्ता च, अधिकं प्रमेयं वक्तुं प्रभवन् सर्वेषु वक्ता श्रोता मन्ता घोष्टा ज्येष्ठा एष मे आत्मा अन्तर्पुरुषः इति अन्यत्रापि श्रुतिषु एवं पठ्यते। तस्यैव मुख्यं वक्तृत्वं, प्रथमं वक्तृत्वं, स एव प्रथमवक्ता, स एव मुख्यवक्ता च, प्रकृष्टः वक्ता, प्रथमवक्ता च स एव। तस्मात् अतएव यतः अधिवक्ता, अतएव तं गुरूणामपि गुरुं वदन्ति, अतएव सः गुरुशः गिरिशः उच्यते, गिरित्रः गुरुत्रः उच्यते। यस्मात् स एव प्रथमवक्ता, स एव गुरूणां गुरुः। प्रथमः अधिवक्ता इति अत्रापि अन्वयः भवति। प्रथमः भिषक्, उभयत्रापि प्रथमः अधिवक्ता। यतः आदौ सृष्ट्यारम्भे ब्रह्माणं प्रति सर्वाः श्रुतिः उपदिदेश चतुर्मुखः हयग्रीवरूपेण, तस्मात् प्रथमवक्तापि स एव, अधिकवक्तापि स एव। तथा प्रथमो भिषक्, प्रथमः वैद्यः, भवरोगपरिहारकत्वात् सर्वरोगपरिहारकत्वात् च, दैह्यस्य मानसस्य च सर्वस्य रोगस्य परिहारकत्वात् सः भिषक् वैद्यः। प्रथमः दैव्यः, देवानां सम्बन्धी वैद्यः, न तु मनुष्यलोकसम्बन्धी। प्रथमो भिषक्। कथं शिवस्य भिषक्त्वं? सर्वे अपि गदाः, सर्वा अपि रुजः मूलतः मनोमूलाः। आल् द डिसीसेस् आर् बेसिकली सैकलाजिकल् इति अर्वाचीनाः वदन्ति। सर्वा अपि रुजः मूलतः मनोमूलाः। यदि मनः दृढं तर्हि देहोऽपि दृढः भवति। यदि मनसि शङ्कुः वर्तते तदा देहस्यापि दौर्बल्यं जायते। रोगशङ्कया रोगः जायते। यदि कश्चित् अयं रोगः प्रायः मम अस्ति, अयं रोगः मम अस्ति इति यदा निरन्तरं शङ्कते, स रोगः उल्बणो भवति देहे। अहं निरोगः, कोऽपि रोगः मां बाधितुं न प्रभवति इति यस्य मनः दृढं, तत्र रोगाः न प्रभवन्ति बाधितुं तस्य देहम्। एवं तस्मात् मनोमानित्वात् रुद्रस्य मनसः दार्ढ्यदानेन रोगपरिहारकत्वात् रुद्रः भिषक् इत्युच्यते। दैहिकानां रोगाणां मनोमूलत्वात्। न केवलं तथा, स्मरणमात्रेण सर्वरोगनिवारकत्वाच्च सर्वगदवारणः
भिषगित्युच्यते। परन्तु विशिष्य स्मर्तव्यं वर्तते, इदं तु शिवविषये। प्राणोपि प्राणशक्ति इदानीमपि विज्ञानिनः वदन्ति यस्य प्राणशक्तिः अधिका वर्तते तस्य रोगाः न प्रभवन्ति। प्राणशक्तिह्रास एव रोगमूलं, प्राणशक्तिवृद्धिः तस्यैव इदानीम् अयं मे हस्तो भवान् इत्युच्यते किल, टच् इति यदुच्यते तदपि प्राणशक्ति प्रधानमेव तत्र हस्तस्पर्शेन शिरसि देहे एव हस्तस्पर्शेन क्रियते। तस्मात् सर्वरोगनिवारकत्वं प्राणशक्ति, यत्र प्राणशक्तिः अस्ति तस्य रोगाः न प्रभवन्ति। यस्य प्राणशक्तिः ह्रसते स तु रोगी भवति। तस्मात् रोगनिवारकत्वं प्राणस्य प्रथितं। वैद्यो नारायणो हरिः इति भिषक्तं नारायणस्य सर्वत्रापि स्फुटं। न केवलं तथा, अच्युतानन्दगोविन्द नामोच्चारण भीषिताः नश्यन्ति सकलाः रोगाः सर्वरोगनिवारकत्वं। पद्मपुराणे च एतत् पठ्यते। समुद्रमथनकाले विषपानार्थं शिवः आहूतः देवैः। विषं पीत्वा अस्मान् रक्षयति देवाः गत्वा शिवं प्रार्थयामासुः। शिवश्चिन्तामाप कथं विषं पिबेयम् इति। तदानीं तस्य विष्णुः स्मृतः। तेन अच्युताय नमः, अनन्ताय नमः, गोविन्दाय नमः इति नामत्रय जपेन विषं पपाविति पद्मपुराणे कथ्यते। तस्मात् विषनिवारकत्वं समस्तरोगनिवारकत्वं च नामत्रयवाच्यस्य विष्णोः इति। सः दैव्योऽभिषक्, देवानां महादेवस्यापि भिषक् सः अच्युतानन्दगोविन्द नामत्रय जपेन तस्यापि विषदोषपरिहारात्। अद्यवोचदधिभक्ता प्रथमो दैव्योऽभिषक्। अहींश्च सर्वान् जमयन् सर्वाश्च यातु धान्यः। वैद्यः किञ्चकारसः सर्वान् अहीन् जम्भयन् भिषक् बभूव। अहीन् इति देहनाशकाः रोगाः आहयेत्युच्यते। अत्र सर्पा इव देहनाशकाः, सर्पा इव आहयैव ये आधयः व्याधयश्च अत्र हि शब्दः। अहींश्च सर्वान् जम्भयन्, देहमूलान् मनोमूलांश्च सर्वान् रोगान् जम्भयन् नाशयन् सः भिषक् उच्यते। न केवलम् अहीन् जम्भयन्, सर्वाश्च यातुधानीयः। यातुधानीः, यातुः इति यातना उच्यते। यातुं दधति इति यातुधान्यः, यातनाप्रदाः। दुष्टशक्तिः, आसुरी शक्तिः यद्यत् मनसः यातनां ददाति तत्सर्वं यातुधान्य शब्देन उच्यते। अतः विशिष्य यातुधान्य इति मनोरोगाः उच्यन्ते। यातुधान्यः दुष्टशक्तिश्च जम्भयन् नाशयन् सः दैव्योऽभिषक्। तेन इदानीं रुद्रशब्दः व्याख्यातो भवति। भिषक् इति रुजां दर्वणतः रुद्रः इति यौ अर्थः शास्त्रेषु पठ्यते तदिदं समर्थितं भवति। रुजां द्रवणतः भिषक्, अत एव रुजां द्रवणतः रुद्रः। रुजां द्रवणतः वायुरपि भिषक्, नारायणस्य भिषक्। वैद्यो नारायणो हरिः इति स्फुटं तस्य। एवं स्तुत्वा इदानीं सूर्यस्थितं शिवं, सूर्यस्थितं प्राणं, सूर्यस्थितं नारायणं, गायत्री प्रतिपाद्यं नारायणं विशिष्य स्तौतिम् उपरितनेन मन्त्रेण। असौ यस्ताम्रो अरुणः उत बभ्रुस्मङ्गलः ये चेमां रुद्र अभितो दिक्षुषिता सहस्रशो वैशाम्हेड ईमहे। अत्र असौ यस्ताम्रो अरुणः इति प्रथमः पादः, उत बभ्रुस्सुमङ्गलः इति द्वितीयः पादः, ये च इमां रुद्र अभितः, ये च इमां रुद्र अभितः अष्टाक्षराणि। तत्रापि दिक्षुश्रिताः सहस्रशः, तत्रापि अष्टाक्षरत्वं। परन्तु पञ्चमः पादः अवैशाम्हेड ईमहे, अवैशाम्हेड ईमहे इत्येतत् सहस्रशो वैशाम् इति अकारः प्रश्लिष्य पठ्यते। विश्लिष्य पठनेन अष्टाक्षरत्वम्। अष्टाक्षराणि अत्र सर्वत्रापि पादेषु, तेन अष्टाक्षरः पञ्चपादः मन्त्रोऽयं। पञ्चपादः अष्टाक्षराः पञ्चपादाश्चेत् 40 अक्षराणि भवन्ति। तस्मात्
अनुष्टुभा यदा पंच अनुष्टुपादाः संगृह्यन्ते तदानीं सा पंक्तिश्छन्दो भवति। 40 अक्षरात् पंक्तिश्छन्दो नाम 40 अक्षराणि। 8 अक्षराणि प्रतिपादन चेत् 5 पादाः, 10 अक्षराणि प्रतिपादन चेत् 4 पादाः, एवं भवति। अथवा 12 नैव 12 ततः 8 एवं चेदपि भवति। 12 8 चेदपि भवति। एवं 12 पादद्वयं 8 पादद्वयं चेदपि पंक्तिश्छन्दो भवति। 8 अक्षराणि 5 पादेषु चेदपि पंक्तिश्छन्दो भवति। 10 पादचतुष्टयं चेदपि पंक्तिश्छन्दो भवति। वेदेषु आहत्य अक्षरसंख्या गण्यते। 40 अक्षराणि यत्र भवन्ति सा पंक्तिः। अहो विराट् इति नामान्तरं, विराट् इति च नाम, विराट् छन्दः इति उच्यते। तस्मात् इयं पञ्चपादा अनुष्टुप्, अतः पंक्तिश्छन्दः। इदानीं शिवस्य अष्टमूर्तिषु एकः सूर्यः। या सृष्टिस्रष्टाद्य वहति याचो ये द्वे कालं विधत्तः सूर्यचन्द्रौ। सूर्यचन्द्रौ शिवस्य अष्टमूर्तिषु चन्द्रः सूर्यस्य यजमानः, पञ्चभूतानि च। पञ्चभूतानि चन्द्रसूर्यौ यजमानश्च इत्यष्टौ मूर्तयः शिवस्य। तस्मात् सूर्यः शिवस्य अष्टमूर्तिषु एकः। सूर्यः शिवप्रतीकतया उपास्यते। सूर्ये स्थितं शिवं यदा उपासते ज्ञानिनः तदा सूर्यः प्रतीको भवति। सूर्यप्रतीके शिवोपासनं। तथा प्राणः, सूर्ये प्राणः स्थितः, प्राणे नारायणः स्थितः। तस्मात् सूर्यप्रतीके प्राणोपासनं यदा क्रियते तदा सूर्योपस्थानं भवति। एवं यदा सूर्यस्थितं नारायणम् उपासते गायत्र्या तदापि सूर्यः प्रतीकतया उपास्यते। सूर्यप्रतीके नारायणोपासनं, सूर्यप्रतीके प्राणोपासनं, सूर्यप्रतीके शिवोपासनम् इति त्रिविधम् उपासनं भवति। तत् त्रिविधमपि अस्मिन् मन्त्रे उच्यते। असौ यस्ताम्रो अरुणः उत बभ्रुः सुमङ्गलः। असौ यस्ताम्रः, उदयावसरे उदयकाले ताम्रः भासते। इदानीं ताम्रवत् रक्तवर्णः। ततः परम् अरुणो भवति। यदा ऊर्ध्वं दिगमिष्यति सूर्यः, यथा ऊर्ध्वं गच्छन्निव प्रतीयते, तदानीम् आदौ उदयकाले रक्तवर्णः प्रतीयते, अस्तमयकालेपि रक्तवर्णः प्रतीयते। यदा उपरि गच्छति, किञ्चित् किञ्चित् उपरि गच्छति, तदा रक्तवर्णं विहाय अरुणवर्णो भवति, ईषद्रक्तः भवति। अरुणः इति सूर्यस्यैव नाम, तस्य प्रथितः वर्णः अरुणः। उद्यद्भास्वसमाभासः इत्यत्र रक्तवर्णत्वम् उच्यते, ईषद्रक्तत्वं, सुवर्णवर्णत्वं। ततः अरुणवर्णो भवति। यदा मेघावृतो भवति तदा बभ्रुर्भवति। स एव असौ यस्ताम्रः अरुणः उत बभ्रुः। अयम् असौ इति उपरि दृश्यमानः सूर्यस्थितः शिवः, प्राणः नारायणो वा उदयावसरे ताम्रो भवति, उत उदयानन्तरम् अरुणो भवति। यदा मेघेन आवृतः भवति, आवृयते मेघजालेन, तदा बभ्रुर्भवति। परन्तु यथा कथा भवतु, यथा कथा च भवतु, सर्वत्रापि उदयदशायां तथा मध्याह्नवेलायां मेघावरणदशायामपि सः सुमङ्गलः। ये च इमां रुद्रा अभितो दिक्षु श्रिताः। इदानीम् उदयकाले ताम्रः, ततो अरुणः ईषद्रक्तः, ततः मेघावृतः बभ्रुः, सर्वत्रापि सुमङ्गलः इत्यासीत्। इदानीं रुद्रस्य अधिष्ठानभूते सूर्ये परितः रुद्राः दृश्यन्ते। परितः रुद्राः इति परितः रश्मयः, रुद्रस्य रुद्राः, परितः ये रुद्राः दृश्यन्ते, रुद्राः ये इमाम् अभितः, इमां भूमिम् अभितः, इमम् अभितः इति याजुषः पाठः, शुक्लयाजुषः, शुक्लयजुर्वेदे इमं सूर्यम् अभितः इति, ये चैनम् अभितः इति पठन्ति ते। ये च इमां रुद्राः, इमां भूमिम् अभितः ये रुद्राः वर्तन्ते, सूर्यमण्डलात् आगताः भूमिम् आवृत्य तिष्ठन्तः रश्मयः रुद्राः उच्यन्ते। तेऽपि किलम् औष्ण्येन रोदयन्ति। ये च इमां रुद्राः अभितो दिक्षु श्रिताः, सर्वतो दिशम् इमाम् अभितः, भूमिम् अभितः सर्वतो दिशं
सर्वासु दिक्षु सहस्रश स्थिताः सहस्ररश्मिः इत्येव सूर्यस्य नाम सहस्रमिति बहुत्ववचनः केवलं न केवलं सहस्राणि इति नार्थः सहस्राणि अनन्तानि बहूनि सहस्रशः ये शिताः यश्च येषां हेडः हेडः इत्यस्य वैदिकाः सर्वे व्याख्यातारः कोपः इत्यर्थं वर्णयन्ति परन्तु रश्मीनां कः कोपः व्याख्यातॄणाम् अज्ञानमेव तत्र न तु रश्मीनां कोपः क्रोडः हेडः इति हेड् अनादरे इति धातुः वर्तते हेड परिवेष्टने इति धातुः वर्तते हेड् गतौ इति धातुः वर्तते तस्मात् हेडः इत्यस्य कोपः इत्यर्थे एव क्लिष्टः धातुपाठ्येन न सङ्गच्छति सोऽर्थः हेडः इति परिवेष्टनम् आवरणं हेडः इति परिवेष्टनं भवति हेडवेष्टने हेड् गतौ चलनं भवति परितः चलनमपि भवति यश्च येषां हेडः नाम भूमौ परितः वेष्टनम् आवरणतया स्थितिः आहो परितः चलनं रश्मीनां यश्च येषां हेडः तम् अवईमहे हेडः इति वर्तते तम् इति अध्यार्तव्यं यः हेडः तं वयम् अवस्थिताः अधस्तास्थिताः उपरि स्थितं तस्य रश्मिजालम् ईमहे शरणं गच्छामः स्तुमः प्रार्थयामः इत्यर्थः इदम् एवं प्राणोऽपि सूर्यः स्तूयते एवं नारायणोऽपि सूर्यः स्तूयते अथ च प्राणपरतया विशिष्टः अर्थः अत्र प्रतिभाति प्राणपरतया चेत् अत्र अरुण ताम्रः इति ताम्रमुखः हनुमान् उच्यते अरुणः इति उद्यदरुणवर्णः भीमः उच्यते प्रोद्यदादित्यवर्णत्वं विष्णोरपि वर्तते पुनर्द्रविप्रकरम् उद्यद्रविप्रकरम् अच्युतम् उद्यद्रविप्रकरप्रभं तस्मात् अरुणवर्णः भीमः उच्यते सदा हृदि भगवतः भरणात् बभ्रुः मध्वः उच्यते बभ्रुः इति शब्दस्य अर्थः एव तथा भरति भरणात् बभ्रुः इति निर्वचनमेव तथा बभ्रुः इत्यस्य व्याकरणे सर्वेपि निर्वचनकाराः एकमेव निर्वचनं वदन्ति भरति इति बभ्रुः इति भरणात् बभ्रुः तत्र भृञ्धातोः दुर्भावम् आचक्षते यथा याति इति ययुः तथा भरति इति बभ्रुः इति भकारस्य दुर्भावः धातोः अक्षरस्य दुर्भावः ततः परं रुः प्रत्ययः इत्यादिकं यत्किञ्चित् यः शब्दः श्रूयते यादृशशब्दः श्रूयते यदक्षरमन्त्रे श्रूयते तस्यैव प्रत्ययत्वं ते मन्यन्ते तदन्यत् परन्तु बभ्रुः इत्यस्य भरति इति सदा हृदि भगवतः भरणात् बभ्रुः इति रूपत्रयमपि बभ्रुशब्दवाच्यं भवति परन्तु तत्र विशिष्य उच्यते ताम्रः इति ताम्रमुखः हनुमान् उच्यते अरुणवर्णः भीमः उच्यते हृदि भगवतः भरणात् बभ्रुः मध्वः उच्यते न केवलं वर्णमात्रेण ताम्रः इत्यस्य कोऽर्थः ताम्रः इति ताम्रवर्णः इत्येको अर्थः परन्तु ताम्रशब्दस्य कोऽर्थः ताम्रः तमुकाङ्क्षायाम् इति धातुः सदापि ताम्यति भगवन्तं काङ्क्षति इति ताम्रः भगवत्प्रिय इत्येव अर्थः अथवा हनुमति ताम्रशब्दः सदापि रजनीचराणां विनाशं ताम्यति इति ताम्रः राक्षससंहारेच्छुरि इत्यर्थः अरुणवर्णः भीमः इति वर्णः अरुणशब्दस्य कोऽर्थः अर्यति इति अरुण इति अर्यते ऋगतौ इयर्ति अर्यते मास्तु इयर्ति इति अरुणः ऋगतौ इयर्ति गच्छति इत्यर्थः सदा भगवन्तं मनसा गच्छति इति वा आहो भीमप्रत्यय विशेषार्थश्चेत् यथा राक्षससंहारं ताम्यति इति हनुमत्प्रत्यय व्याख्यायी तथा इयर्ति कौरवसेनामिति अरुणः शत्रुसेनागमनार्थं कौरवसेनां शत्रुरपि तरुणारुणवर्णश्च भवति एवं भगवतो भरणात् बभ्रुः मध्वः अतः असौ यस्ताम्रः यो अरुणः यो त बभ्रुः त्रयोऽपि सुमङ्गलाः असौ यस्ताम्रो अरुणः उत बभ्रुः सुमङ्गलः ततः ये चेमां रुद्रा अभितो दिक्षुश्रिताः सहस्रशः प्राण तस्य हनुमतः
ये रुद्राः अभितो दिक्षुश्रिताः सहस्रशः कपिसेनाः रुद्राः रोदकाः शत्रूणां राक्षसानां ये च इमाम् अभितः रुद्राः दिक्षुश्रिताः सहस्रशः सहस्रशः दिक्षुश्रिताः रुद्राः राक्षसरोदकाः रुद्राः कपिसेनाः हनुमन्तं प्रति ततः परं ये च इमाः रुद्राः अभितो दिक्षु पाण्डवसेनाः कौरवसेनां रोदयन्ति इति ये च इमां रुद्राभितो दिक्षुश्रिताः एवं ये च इमाः रुद्राः मायिनां रोदकाः तत्त्ववादिनः दिक्षुश्रिताः मध्वं दासाः ये च इमां रुद्राः अभितो दिक्षुश्रिताः सहस्रशः वर्तन्ते तेषाम् येषां यो हेडः समस्तासु दिक्षु समस्तायां भूमौ व्याप्तिः इत्यर्थः हेड आवेष्टनं व्याप्तिः चलनं गमनञ्च तदर्थं तान् अवस्थासु स्थिताः वयम् ईमहे शरणं गच्छामः प्रार्थयामः इति ससैन्यस्य हनुमतः ससैन्यस्य भीमस्य सज्ञानिनः मध्वस्य स्तुतिः अत्र विशिष्य अस्मिन् मन्त्रे प्रतीयते ततः परं नारायणः सूर्यगतो नारायणः ताम्रः मध्याह्ने ततः परं वरुणः मेघावतः बभ्रुः इति सूर्यगतः गायत्री प्रतिपाद्यः नारायण एव स्वरसतः प्रतीयते सूर्यगतो ये चेमे रुद्राः ततः परं नारायणः स्तुतः ताम्रः अरुणः बभ्रुः इति सूर्यगतः नारायणः स्तुतः स च सर्वात्मा सुमङ्गलः मङ्गलानां च मङ्गलं पवित्राणां पवित्रं यः ये च इमां रुद्राः अभितः इमां भूमिम् अभितः ये स्थिताः रुद्राः रश्मये इत्यर्थः सूर्यमण्डलाद् आगत्य भूमिं स्पृशन्तः ये रश्मयः ते रुद्राः ऋजुं द्रावयन्ति इति रुद्राः इति मुख्योऽर्थः रोदयन्ति इति अमुख्योऽर्थः यस्मात् तत्र सूर्यकिरणेषु स्थित्वा प्राणशक्तिप्रदानेन जीवयति भगवान् तत्र सूर्यकिरणेषु स्थितत्वादेव तस्य केशवः इति ऋषिकेश इति च नाम केशेषु स्थित्वा हर्षयति इति ऋषिकेशः केशेषु वर्तते इति केशवः सूर्यकिरणस्थिताः भगवद्रूपविशेषाः रुद्राः इत्युच्यन्ते केवलं न केवलं सूर्ये स्थितः भवान् सूर्यकिरणेषु स्थितः सहस्रशः सूर्यकिरणेषु स्थितः प्राणशक्तिप्रदः लोकस्य सूर्यकिरणद्वारा सोलार् एनर्जि इत्युच्यते किल प्राणशक्तिप्रदः सहस्रात्मा भगवान् अत्र रुद्रः इत्युच्यते ये च मे रुद्रा अभितो दिष्टुष्टिताः अव येषां हेड्यः येषां यः हेडः स्वर्गलोकात् भूलोकं प्रति चलनं लोकोद्धारार्थम् अस्मान् जीवयितुं स्वर्गलोकात् भूमि प्रत्यागतः रश्मिषु स्थितः ऋषिकेशः तस्मात् तम् ईमहे शरणं गच्छामः इत्यर्थः ॐ सहनावतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः